नमः सखिभ्यः सर्वेषां सुस्वागतम्। अद्य एकः श्लोकः अस्ति, भवन्तः सर्वे ध्यानेन शृण्वन्तु। अनभ्यासे विषं विद्या, अजीर्णे भोजनं विषं, विषं सभा दरिद्रस्य वृद्धस्य तरुणी विषम्। अर्थात अनभ्यासे न अभ्यासे न तत्पुरुषसमासः अस्ति अत्र। तर्हि न अभ्यासे भवतां सर्वेषां पार्श्वे याः विद्यायाः स्वरूपम् अस्ति तत् सर्वदा अभ्यासं करणीयम्। अन्यथा ताः सर्वाः विद्याः विषतुल्यं भविष्यति। अनभ्यासे विषं विद्या, विषतुल्यं नाम कदाचित् स्मरणे न आयाति, एवं रूपेण चलिष्यति। तर्हि सर्वदा विद्यायाः अभ्यासं करणीयम्। अनभ्यासे विषं विद्या। अजीर्णे भोजनं विषम्, अर्थात् यदा उदरे अजीर्णस्य प्रभाव आयाति तदा भोजन न करणीयं, जलपान करणीयं, किञ्चित् समयानन्तरम् अथवा बहु समयानन्तरं भोजन करणीयम्। अजीर्णसमये भोजनं न करणीयम्। अनभ्यासे विषं विद्या, अजीर्णे भोजनं विषं। विषं सभा दरिद्रस्य। पश्यन्तु मित्राणि, अत्र दरिद्रस्य इति शब्दः अस्ति। अत्र दरिद्र नाम ये दरिद्रजनाः तथा च ये मूढाः, ये मूर्खाः, नाम दरिद्रजनाः सर्वे सभायां सर्वे सन्ति खलु। सर्वे जनाः तत्र आगत्य शास्त्रस्य चर्चा कुर्वन्ति, तथा च यानि यानि कार्याणि सन्ति ते कुर्वन्ति। तस्य एकः जनः यदि गच्छति, सः मूर्खः अथवा दरिद्रः भवति, तर्हि तस्य आदरः तत्र नास्ति। अस्तु, अनभ्यासे विषं विद्या, अजीर्णे भोजनं विषं, विषं सभा दरिद्रस्य वृद्धस्य तरुणी विषम्। अत्र आयाति एकः प्रसङ्गः। पश्यन्तु मित्राणि, वृद्धस्य तरुणविषं। साम्प्रतिकसमये, साम्प्रतिककाले इदानीं ये वृद्धजनाः सन्ति, अत्र उदाहरणरूपेण पश्यामः, ये वृद्धजनाः सन्ति ते सर्वदा किं कुर्वन्ति? पौत्रः अस्ति, तत् सः वृद्धजनः आह्वयति, अरे बालक अत्र आगच्छतु, मह्यं जलकूपी ददातु। एवं रूपेण सः वृद्धजनः वदति, नोऽहं, सः वृद्धजनः वदति। तर्हि सः बालकः किं करोति? तरुणः यः अस्ति सः किं करोति? वा तरुणी या अस्ति सा किं करोति? न न न, अहं न गमिष्यामि, अहं दूरवाणी पश्यामि। एवं रूपेण सः वदति। साम्प्रतिककाले अन्येक उदाहरणं भवति, वृद्धजनाः तरुणी विषं नाम वृद्धजनाः किं कुर्वन्ति? तरुणी नाम सा बालिका अस्ति, सा मम पुत्री। एवं रूपेण वृद्धजनः चिन्तयति,